ज्ञानशक्तिमुमां दृष्ट्वा यद्दृष्टं योमि शिम्भुना यच्चोक्तं ब्रह्मणा पूर्वं शरीरं तु शरीरिणा यच्चापि हसितं तेन देवेन परमेष्टिना एतत्कार्यचतुष्केण पृथिव्याञ्च चतुष्वपि प्रदीप्तास्यो महादीपः कुमारो भसयिन्दिशः दिशः परमेष्टिगुणैर्युक्ता साक्षात् उत्पन्नमात्रो देवानाम् योषितः सम्प्रमोहयल् कान्त्या दीप्त्या तथा मूर्त्या रूपेण च महात्मवान् तद्दृष्ट्वा रूपं कुमारस्य महात्मनः उमानिमीशनेत्राभ्यां तमपश्यति भामिनी श्रीपरमेश्वर उवाच विनायको विघ्नकरो गजासो गणेशनामा च भवस्य पुत्रः एते च सर्वे तव यान्तु भृत्या विनायकाः क्रूरदृशः प्रचण्डाः उच्चुष्मदानादिविवृद्धदेहः कार्येषु सिद्धं प्रतिपादयन्तः च देवेषु तथा मुख्येषु कार्येषु चान्येषु महानुभावात् अग्रेषु पूजाम् लभतेऽन्यथा च వినాశై్యశ కార్యసిద్ధ్యతముక్ పరమేశరేణ సురై సము కాచన కుంభసంస్తై జలైస్తా సవభిషిక్గాత్ర రజరాజేంద్రవినాయకా దృష్ట్వాిషిచ్యమానంతు देवास्तं गणनायकौ तुष्टुवुः प्रयताः सर्वे त्रिशूलस्त्रस्य सन्निधौ त्रिशूलास्त्रस्य सन्निधौ नमस्ते गजवक्त्राय नमस्ते गणनायका వినాయక నమస్తేస్ నమస్తే విక్రమా నమస్తేస్ విఘ్నకర్త్రే నమస్తే సర్పమేఖల నమస్తే రుద్రవక్ోద్ధ ప్రలంబజఠరాశ్రి सर्वदेव नमस्काराद विघ्नं कुरु सर्वदा विघ्नं कुरु सर्वदा श्रीपार्वत्युवाच अपुत्रोऽपि लभते पुत्रा न धनोऽपि धनं लभेत् यं यमिच्छेत् मनसा तं तं लभति मानवः एवं स्तुतस्तदा देवै महता गणनायकः अभिषिक्तस्य रुद्रस्य सोमस्यापत्यतां गतः एतस्यां भुक्त्वा भक्त्या गणपतिं आराधयति तस्यासु तुष्यते नास्ति संशयः आराधयति तस्यासु तुष्यते नास्ति संशयः यश्चैतत्पटे स्तोत्रं यच्चैतृणुयात्सदा न तस्य विघ्ना जायन्ते न पापं सर्वदा नृपा ज्ञानशक्तिमुमां दृष्ट्वा यद्दृष्टं योम्नि शिम्भुना यच्चोक्तं ब्रह्मणा पूर्वं शरीरं तु शरीरिणा <laughs> यच्चापि हसितं तेन देवेन परमेष्टिना एतत्कार्यचतुष्केण पृथिव्याञ्च चतुष्वपि प्रदीप्तास्यो महादीपः कुमारो भसयिन्दिशः दिशः परमेष्टिगुणैर्युक्ता साक्षात् उत्पन्नमात्रो देवानां योषितः सम्प्रमोहयल् कान्त्या दीप्त्या तथा मूर्त्या रूपेण च महात्मवान् तद्दृष्ट्वा परमरूपं कुमारस्य महात्मनः उमानिमीषनेत्राभ्यां तमपश्यति भामिनी श्रीपरमेश्वर उवाच विनायको विघ्नकरो गजासो गणेशनामा च भवस्य पुत्रः एते च सर्वे तव यान्तु भृत्या विनायकाः क्रूरदृशः प्रचण्डाः कुच्चुष्मदानादिविवृद्धदेहः कार्येषु सिद्धं प्रतिपादयन्तः च देवेषु तथा मुख्येषु कार्येषु चान्येषु महानुभावात् अग्रेषु पूजां लभतेऽन्यथा च వినాశై్యశ కార్యసిద్ధు ఇవముక్ పరమేశ్వరేణ సురైసము కాచన కుంభసంస్తై జలైస్తా రాజేంద్ర వినాయకానా दृष्ट्वाभिषिच्यमानं मानन्तु देवास्तं गणनायकौ तुष्टुवुः प्रयताः सर्वे त्रिशूलस्त्रस्य सन्निधौ त्रिशूलास्त्रस्य सन्निधौ नमस्ते गजवक्त्राय नमस्ते गणनायका వినాయక నమస్తే నమస్తే విక్రమా నమస్తేస్తు విఘ్నకర్త్రే నమస్తే సర్పేఖలా నమస్తే రుద్రవక్ోద్ధ ప్రలంబజఠరాశ్రి सर्वदेव नमस्काराद विघ्नं कुरु सर्वदा विघ्नं कुरु सर्वदा श्रीपार्वत्युवाच अपुत्रोऽपि लभते पुत्रा न धनोऽपि धनं लभेत् यं यमिच्छेत् मनसा तं तं लभति मानवः एवं स्तुतस्तदा देवै महता गणनायकः अभिषिक्तस्य रुद्रस्य सोमस्यापत्यतां गतः एतस्यां यस्थिलान् भुक्त्वा भक्त्या गणपतिं नृपा आराधयति तस्यासु तुष्यते नास्ति संशयः आराधयति तस्यासु तुष्यते नास्ति संशयः यश्चैतत्पटे स्तोत्रं यच्चैतृणुयात् सदा न तस्य विघ्ना जायन्ते न पापं सर्वदा नृपा इति पुत्रगणपतिस्तोत्रं सम्पूर्णम्